श्रीगणेशाय नमः श्रीगुरुभ्यो नमः श्रीमात्रे नमः श्रीगोमात्रे नमः श्रीश्यामला षोडशनामस्तोत्रम् अथ ध्यानम् माणिक्यवीणामुपलालयन्तीम् मदालसां मा मञ्जुलवाग्विलासा माहेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागशोणे पुष्पबाणहस्ते नमस्ते जगदेकमातः मातामरकतश्यामा मातङ्गी मदशालिनी कुर्यात्कटाक्षं कल्याणी कदम्बवनवासिनी सङ्गीतयोगिनी श्यामा श्यामला मन्त्रनायिका मन्त्रिणी सचिवेसि प्रधानेसि सुकप्रिया वीणावती वैणिकीयी मुद्रिणी प्रियकप्रिया नीपप्रिया कदम्बेसी कदम्बवनवासिनी మదా ఇది శ్రీ లలితోపాఖ్యానే శ్రీ శ్యామలా స్తోత్రం దేశం క్షేమంగా ఉండాలి ధర్మం రక్షింపబడాలి